नमो नमः। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अथ संज्ञाप्रकरणम्। ऐ उडरिलिरिक ए ओंग ऐ औच हय वरट लण इङ मंगण नम झभय घढ धश जव गड दश खफ छठ थ चट तव कपय शश शर हल इति माहेश्वराणि सूत्राण्यडादि संज्ञार्थानि एषामन्त्या इतः। हकारादिस्वकार उच्चारणार्थः लणमध्ये कृत्संज्ञकः। हलन्त्यम् उपदेशयन्त्यं हलित् स्यात्। उपदेश आद्योच्चारणं सूत्रेष्वदृष्टं पदं सूत्रान्तराद् अनुवर्तनीयं सर्वत्र। अदर्शनं लोपः प्रसक्तस्यादर्शनं लोपसंज्ञं स्यात्। तस्य लोपः तस्येतो लोपः स्यात्। णादेव अणाद्यर्थाः आदिरन्त्येन सहेता अन्त्येनेता सहित आदिर्मध्यगानां स्वस्य च संज्ञा स्यात् यथाडिति। अ इ उवर्णानां संज्ञा एव मचहल इत्यादयः। उकालो ह्रस्व दीर्घप्लुतः उश्च ऊश्च ऊश्च वह वाम काल इव कालो यस्य सोऽच क्रमाद् ह्रस्व दीर्घप्लुत संज्ञा स्यात् सा प्रत्येकम् उदात्तादि भेदेन त्रिधा। उच्चैरुदात्तः नीचैरनुदात्तः समाहारः स्वरितः सा नवविधोऽपि प्रत्येकम् अनुनासिकत्वाननुनासिकत्वाभ्यां द्विधा। मुखनासिका वचनोनुनासिकः मुख सहित नासिकयोच्चार्यमाणो वर्णोनुनासिक संज्ञा स्यात् तदित्थम्। आ इ उ रि एषां वर्णानां प्रत्येकम् अष्टादश भेदाः। लृ वर्णस्य द्वादशतस्य दीर्घाभावात् एचामपि द्वादशतेषां ह्रस्वाभावात्। तुल्यास्य प्रयतनं सवर्णं ताल्वादीयस्थानम् आभ्यन्तर प्रयतनश्चेते तद्वयं यस्य येन तुल्यं तन्मिथः सवर्णसंज्ञं स्यात्। ऋवर्णयोर्मिथः सावर्ण्यं वाच्यम्। अकुः विसर्जनीयानां कण्ठः इचु यसानां तालु ऋटुनषाणां मूर्धा लृतुलसानां दन्ताः उपोपधमानीयानाम् ओष्ठो इयमङ्गणनानां नासिका च। एदैतोः कण्ठतालु ओदौतोः कण्ठोष्ठं वकारस्य दन्तोष्ठं जिह्वामूलीयस्य जिह्वामूलं नासिकानुस्वारस्य यत्नो द्विधा आभ्यन्तरो बाह्यश्च आद्यः पंचधा। स्पृष्टे सत् बिभृत संभृत तत्र स्पृष्टं प्रयतनं स्पर्शानां ईषत् स्पृष्टमन्तःस्थानां ईषत् बिभृत मूष्मणां बिभृतं स्वराणां ह्रस्वस्यावरणस्य प्रयोगे संवृतं प्रक्रियादशायां तु बिभृतमेव। बाह्यप्रयतनस्त्वेकादशधा विवारः संवारः श्वासो नादो घोषो अल्पप्राणो महाप्राण उदात्तोऽनुदात्तः स्वरितश्चेति। खरो विवारः श्वासाघोषाश्च हसः संवारा नादा घोषाश्च। वर्गाणां प्रथम तृतीय पंचमा यणश्चाल्पप्राणाः वर्गाणां द्वितीय चतुर्थो सलश्च महाप्राणाः। कादयो मावसानाः स्पर्शाः यडो अन्तःस्थाः सल ऊष्माणः अचः स्वराः अहका अहखा इति कखाभ्यां। प्रागर्ध विसर्ग सदृशो जिह्वामूलीयः अहप अहफा इति पपाभ्यां। प्रागर्ध विसर्ग सदृशो जिह्वामूलीयः अहप अहफा इति पफाभ्यां। प्रागर्ध विसर्ग सदृश उपधमानीयः अंग अह इत्यचः प्रावनुस्वार विसर्गौ। अणुदित सवर्णस्य च प्रत्ययः प्रतीयते विधीयत इति प्रत्ययः अविधीयमानो अणुदित सवर्णस्य संज्ञा स्यात्। अत्रैमाण परेण डकारेण कुचुटुतुपु एते उदितः तदेवम्। आ इत्यष्टादशानां संज्ञा तथेकारो कारो ऋकारस्त्रिंशतः एवं ऋकारोऽपि एचो द्वादशानां अनुनासिका अनुनासिक भेदेन यवला द्विधाः। तेनानुनासिकास्ते द्वयोर्द्वयोः संज्ञाः परः सन्निकर्षः संहिता वर्णानामतिशयितः संनिधिः संहिता संज्ञा स्यात्। हलोऽनन्तराः संयोगः अजभिरव्यवहितः हलः संयोग संज्ञाः स्युः। सुतिङन्तं पदं सुबन्तं तिङन्तं चापदसंज्ञं स्यात् इति संज्ञाप्रकरणम्। अथ अच संधिः इको यणचि इकः स्थाने यण स्यादचि संहितायां विषये सुधि उपास्य इति स्थिते तस्मिन्निति निर्दिष्टे पूर्वस्य सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेणाव्यवहितस्य पूर्वस्य बोध्यं स्थाने अन्तरतमः प्रसंगे सति सदृशतम आदेशः स्यात्। सुधय उपास्य इति जाते अनचिच अचः परस्य यरुद्वेवास्तोनात्वचि इति धकारस्य द्वित्वेन सुधय उपास्य इति जाते। झलां झसि स्पष्टम् इति पूर्वधकारस्य धकारः संयोगान्तस्य लोपः संयोगान्तं यत्पदं तदन्तस्य लोपः स्यात्।
अलोऽन्त्यस्य षष्ठी निर्दिष्टोऽन्तस्याल आदेशः स्यात् इति लोपे प्राप्ते यणः प्रतिषेधो वाच्यः शुद्ध्युपास्यः मध्वरिः धात्रंसः लाकृतिः एचोयवायावः एचः क्रमादयवायाव एते सिवरचि यथा संख्यमनुदेशः समानां समसंबंधी विधि यथा संख्यम स्यात् हरये विष्णवे नायकः पावकः वान्तो ई प्रत्यये यकारादौ प्रत्यये परे ओदौ तोरौ आव एतौ स्तः गव्यं नाभ्यम् अध्वपरिमाणे च गव्यूतिः अदेङ्गुणः अत एङ् च गुणसंज्ञः स्यात् तपरस्तत्कालस्य तः परो यस्मात्श्चातात् परश्चोच्चार्यमाण समकालस्यैव संज्ञः स्यात् आदगुणः अवर्णादिचि परे पूर्वपरयोरेको गुण आदेशः स्यात् उपेन्द्रः गङ्गोदकम् उपदेशे अजनुनासिक इत उपदेशेनुनासिको जित संज्ञः स्यात् प्रतिज्ञानुनासिक्याः पाणिनीयाः लणसूत्रस्था वर्णेन सहोच्चार्यमाणो रेफोरलयो संज्ञाः उरणरपरः रि इति त्रिंशतः संज्ञेतयुक्तं ततस्थाने योणसारपरः सन्नेव प्रावर्तते कृष्णर्धितवल्कारः लोपः साकल्यस्य अवर्णपूर्वयोः पदान्तयोरवयोर्लोपो वासि परे पूर्वत्रा सिद्धं सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्धा त्रिपाद्याम् अपि पूर्वं प्रति परं शास्त्रं सिद्धं हर इह विष्ण इह विष्णविः वृद्धिरादैच आदैच वृद्धि संज्ञः स्यात् वृद्धिरेचि आदैचि परे वृद्धिरेकादेशः स्यात् गुणापवादः कृष्णैकत्वं गङ्गौखः देवैश्वर्यं कृष्णौत्कण्ठ्यम् एते धत्यूट्सु अवर्णादेजाद्योरेते धत्योरूढि च परे वृद्धिरेकादेशः स्यात् उपैति उपैधते पृष्ठौहः एजाद्योः किम् उपेतः मा भवान् प्रेदिधत अक्षारुण्यमुपसंख्यानम् अक्षौहिणीशेना प्रादुहोढोढ्येशैषेषु प्रौढः प्रौढः प्रौढिः प्रैषः प्रैस्यः ऋते च तृतीया समासे सुखेन ऋतः सुखार्तः तृतीयेति किं परमर्थः प्रवत्सतर कम्बलवस्नारणदशानां मृडे प्रारणं वत्सतरारणम् इत्यादि उपसर्गाः क्रियायोगे प्रादयः क्रियायोगे उपसर्ग संज्ञाः स्युः प्रपरा अपसम अनु अवनि सनिरदु सदुरवि आङ्नि अधि अपि अतिसु उत अभि प्रति परि उप एते प्रादयः भुवादेव धातवः क्रियावाचिनो भवादेव धातु संज्ञाः स्युः उपसर्गाद्रिति धातौ अवर्णान्ताद् उपसर्गाद्रिकारादौ धातौ वृद्धिरेकादेशः स्यात् प्रारक्षति एङि परिरूपम् आदुपसर्गाद् एगान्दौ धातौ एङि पररूपम् आदुपसर्गादेगान्दौ धातौ पररूपमेकादेशः स्यात् प्रयुज्यते उपोषते अचोन्त्यादिति अचां मध्ये योन्त्यः स आदिर्यस्य तट्टि संज्ञं स्यात् अचोन्त्यादिति अचां मध्ये योन्त्यः स आदिर्यस्य तट्टि संज्ञं स्यात् तच्चटेः सकन्धुः करकन्धुः मनीषा आकृतिगणो यं मारतण्डः ओमाङ्गोश्च ओमि आङ्गिचात् परे पररूपम् एकादेशः स्यात् शिवायों नमः शिव एहि अन्तादिवच्च योर्यमेकादेशः स पूर्वस्यान्तवद् प्रत्यादिवत् शिवेहि अकाशवर्णे दीर्घः अकाशवर्णे च परे पूर्वपरयोर्दीर्घ एकादेशः स्यात् दैत्यारिः श्रीशः विष्णोदयः होत्रीकारः एङ्गः पदान्तादति पदान्तादेङ्गोति परे पदान्तादेङ्गोति परे पूर्वपरयो पूर्वरूपमेकादेशः स्यात् एङ्गः पदान्तादति पदान्तादेङ्गोति परे पूर्वपरयो पूर्व